ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತಿನಿಂದ ಮಾರ್ಗಶೀರ್ಷ ಮಾಸ ಶುರುವಾಗುತ್ತದೆ. ಇವತ್ತು ಮಾರ್ಗಶೀರ್ಷ ಮಾಸದ ಪ್ರಥಮ ಶುಕ್ರವಾರ. ಈ ದಿನದಂದು ನಾವು ಶ್ರೀ ಶುಕ್ರದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ವೈಭವ, ಸಿರಿ ಸಂಪತ್ತು ಮತ್ತು ಯಶಸ್ಸು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಬಡತನ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಈಗ ಇರುವ ತೊಂದರೆಗಳೆಲ್ಲ ದೂರವಾಗುತ್ತವೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಕೂದಲು ಸೊಂಪಾಗಿ ಬೆಳೆಯಲು ಈ ಒಂದು ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ದಾಸವಾಳದ ಹೂವನ್ನು ಹಾಗೂ ಕಹಿಬೇವಿನ ಎಲೆಗಳನ್ನು ಚೆನ್ನಾಗಿ ತೊಳೆದು ಅದನ್ನು ಮಿಕ್ಸಿಯಲ್ಲಿ ಹಾಕಿ ಸ್ವಲ್ಪ ನೀರನ್ನು ಸೇರಿಸಿ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಈ ಪೇಸ್ಟನ್ನು ತಲೆ ಸ್ನಾನ ಮಾಡುವ ಅರ್ಧ ಗಂಟೆಯ ಮೊದಲು ತಲೆಕೂದಲಿನ ಬುಡಕ್ಕೆ ಹಚ್ಚಿ, ನಂತರ ತಲೆಯ ಮೇಲೆ ಸ್ನಾನ ಮಾಡಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಓಂ ಶ್ರೀ ಶುಕ್ರದೇವಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. ನಮಸ್ತೆ ಭಾರ್ಗವ ಶ್ರೇಷ್ಠ ದೇವದಾನವ ಪೂಜಿತಾ ಯಯಾತಿ ಗುರುವೇ ತುಭ್ಯಂ ನಮಸ್ತೆ ಕವಿನಂದನಾ. नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना।